జై శ్రీమన్నారాయణ నేను మీ వాణి సత్యాన్ని శ్రీ విష్ణు పరివార్ ఛానల్ నుంచి మాట్లాడుతున్నానండి వెల్కమ్ టు అవర్ ఛానల్ జై శ్రీమన్నారాయణ అండి ఈరోజు మనం శతశ్లోకి రామాయణంలోని ముప్పై ఒకటవ శ్లోకం నుంచి డెబ్భై రెండవ శ్లోకం వరకు కంటిన్యూస్ గా చూద్దాము చిత్రకూట్రా భరద్వాజస్య శాసనాథ रम्यमावसथम् कृत्वा रममाणावनेत्रयः देवगन्धर्वसङ्काशाः तत्रतिन्यवसन् सुखम् चित्रकूटम् गतेरामे पुत्रशोकातुरस्तथ राजा दशरथस्वर्गम् जगामविलपन्सुतम् मृते तु तस्मिन्भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छद्राज्यम् महाबलः स जगाम वीरो रामपादप्रसादकः गत्वा तु सुमहात्मानम् रामम् सत् पराक्रमम् अयाचद्भ्रातरम् रामम् आर्यभावपुरस्कृतः त्वमीव राजा धर्मज्ञः इति रामम् वधो ब्रवीत रामोऽपि तरः सुमुखः सुमहायशाः न चेच्छत्पितुरादेशात् राज्यम् रामो, चे रामो महाबलः पादुके चास्य राज्याय न्यासं दत्वा पुनः पुनः निवर्तयामा सततो भरतम् भरताग्रजः सकाममनवाप्यैव वा। रामपादावुपस्पृशन् नन्दिग्रामीकरुद्राज्यम् रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धोजितेन्द्रियः रामस्तु पुनरालक्ष्य नगरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यम् रामो राजीवलोचनः विराधं राक्षसं हत्वा करभङ्गम् ददर्शः सुतीक्ष्णम् चाप्यगस्त्यम् च अगस्त्यभ्रातरम् तथा अगस्त्यवचनाच्चैव जग्राहैन्द्रम् शरासनम् खड्गम् च परमप्रेतः तोणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरः सः ऋषयोऽभ्यागमन् सर्वे वथायासुरर रक्षसाम् स तेषाम् प्रतिशुश्राव राक्षसानाम् तथा वने प्रतिज्ञातश्च रामेण वथः संयति रक्षसाम् ऋषीणामग्निकल्पानाम् दण्डकारण्यवासिनाम् तेन तत्रैव वसत जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा उद्युक्तान् सर्वराक्षसान् हरम त्रिशिरसम चैवा दोषणम चैवा राक्षसम निजघान रणे रामः तेषां चैवा पदानुगान वनी तस्मिन् निवासता जनस्थान निवासीनाम राक्षसाम निहतान्यासन सहस्राणि चतुर्दश ततो ज्ञातिवथं श्रुत्वा रावणः क्रोधमुत् सहायं वरयामासा मारीचम् नाम राक्षसम् वार्यमाणः सु बहुशो मारीचेन स रावणः न विरोद्धो बलवता क्षमो रावण तेन ते अनादृत्य तु तद्वाख्यम् रावणः कालचोदितः जगामसहमारीचः तस्याश्रमपदम् तथा तेन मायाविना दूरम् अपवाह्य नृपात्मज जहारभार्यम् रामस्य गृध्रम् हत्वा जटायुषम् गृध्रम् च निहतम् दृष्ट्वा ऋताम् श्रुत्वा च मैथिली राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रम् दग्ध्वा जटायुषम् मार्गमाणो वने सीताम् राक्षसम् सन्तदर्शः कबन्धम् नामरूपेण विकृतम् घोरदर्शनम् तन्निहत्य महाबाहुः ददास्वर्गत सह स कथयामास शबरी धर्मचारिणी श्रमणी धर्म निपुनागेति राघव सोभ्य गज शबरी शत्रुसूदन शबरिया पूजि रामो दशरथात्मज पम्पातीरे हनुमता सङ्गतो वानरेण हनुमद्वचनाच्छैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वम् शंसद्रामो महाबलः आदितस्तद्यथावृत्तम् सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वम् श्रुत्वा रामस्य वानरः चकारसख्यम् रामेण प्रीतश्चैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकथनम् प्रते रामाय वेदितम् सर्वम् ప్రణయా దుఃఖితే ప్రతిజ్ఞాతరామీణ తదా వాలివ్వం ప్రతి బలం త్ర कथयामास वानरः सुग्रीवष्टङ्कितश्चासीत् नित्यं वीर्येण राघवे राघवः प्रत्ययार्थन्तु दुन्दुभिः कायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निधम् उत्स्मयि महाबाहुः प्रेक्ष्य चास्थि महाबलः पादाङ्गुष्ठेन चेक्षीपा सम्पूर्णम् दशयोजनम् बिभेद च पुनः सालान् सप्तैकेन महीषुना गिरिम् रसातलम् चैव जनयन्प्रत्ययम् तदा ततः प्रीतमनास्तेन विश्वस्तः समःकपिः केष्किन्था रामसहितो जगाम च गुहाम् तदा ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गलः पिङ्गळः तेन नादेन महता निर्जगाम हरीश्वरः अनुमान्य तदा ताराम् सुग्रीवेण समागतः निजघान च तत्रैनम् शरेणैकेन राघवः अतः सुग्रीव वचनात् हत्वा वालिनमाहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत स च सर्वान् समानीय वानरान् वानरर्षभः दिशः హనుమాన్ బలి జై శ్రీమారాయణ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే కనుక లైక్ చేయండి అండి షేర్ చేయండి అలాగే సబ్స్క్రైబ్ చేసుకోండి మీ లైక్స్ మాకు చాలా ఇంపార్టెంట్ అండి మీరు అందరూ కూడా లైక్ చేస్తున్నారు ధన్యవాదాలు ఉంటాను